जानकीकान्तस्मरणं जय जय राम राम। श्री सीता लक्ष्मण भरत शत्रुघ्न हनुमत् समेत श्रीरामचंद्र परब्रह्मणे नमः। सर्गः 39 श्लोका नंबर 1। अथ एकोनचत्वारिंशः सर्गः। मणिं दत्त्वा ततः सीता हनूमन्तमथा ब्रवीत् अभिज्ञानमभिज्ञातमेतद्रामस्य तत्त्वतः। मणिं दृष्ट्वा तु रामो वै त्रयाणां संस्मरिष्यति वीरो जनन्या मम च राज्ञो दशरथस्य च। स भूयस्त्वं समुत्साहचोदितो हरिसत्तम अस्मिन् कार्यसमुत्साहे प्रचिन्तय यदुत्तरम्। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तम तस्य चिन्तययो यत्नो दुःखक्षयकरो भवेत्। हनूमन्यत्नमास्थाय दुःखक्षयकरो भव स तथेति प्रतिज्ञाय मारुतिर्भीमविक्रमः। शिरसा वन्द्य वैदेहीं गमनायोपचक्रमे ज्ञात्वा सम्प्रस्थितं देवी वानरं पवनात्मजम्। बाष्पगद्गदया वाचा मैथिली वाक्यमब्रवीत् हनूमन् कुशलं ब्रूयात् सहितौ रामलक्ष्मणौ। सुग्रीवं च सहामात्यं सर्वान् वृद्धांश्च वानरान् ब्रूयास्त्वं वानरश्रेष्ठ कुशलं धर्मसंहितम्। यथा च स महाबाहुर्मां तारयति राघवः अस्माद्दुःखाम्बुसंरोधात् त्वं समाधातुमर्हसि। जीवन्तीं मां यथा रामः सम्भावयति कीर्तिमान् तत्त्वया हनुमन् वाच्यं वाचा धर्ममवाप्नुहि। नित्यमुत्साहयुक्तस्य वाच श्रुत्वा मयेरिताः वर्धिष्यते दाशरथेः पौरुषं मदवाप्तये। मत्सन्देशयुता वाचस्त्वत्तः श्रुत्वैव राघवः पराक्रमे मतिं वीरो विधिवत् संविधास्यति। सीतायास्तद्वच श्रुत्वा हनूमान् मारुतात्मजः शिरस्यञ्जलिमाधाय वाक्यमुत्तरमब्रवीत्। क्षिप्रमेष्यति काकुत्स्थो हरिवृक्षप्रवरैर्वृतः यस्ते युधि विजित्यारीन् शोकं व्यपनयिष्यति। न हि पश्यामि मर्त्येषु नासुरेषु सुरेषु वा यस्तस्य वमतो बाणान् स्थातुमुत्सहते ग्रतः। अप्यर्कमपि पर्जन्यमपि वैवस्वतं यमं स हि सोढुं रणे शक्तस्तव हेतोर्विशेषतः। स हि सागरपर्यन्तां महीं साधितुमर्हति त्वन्निमित्तो हि रामस्य जयो जनकनन्दिनी। तस्य तद्वचनं श्रुत्वा सम्यक् सत्यं सुभाषितं जानकी बहुमीनीतं वचनं चेदमब्रवीत्। ततस्तं प्रस्थितं सीता वीक्षमाणा पुनः पुनः भर्तृस्नेहान्वितं वाक्यं सौहार्दादनुमानयत्। यदि वा मन्यसे वीर वसैकाहमरिन्दम कस्मिंश्चित् संवृते देशे विश्रान्तश्वो गमिष्यसि। मम चैवाल्पभाग्यायाः सान्निध्यात् तव वानर अस्य शोकस्य महतो मुहूर्तं मोक्षणं भवेत्।
ततो हि हरिशार्दूल पुनरागमनायतो प्राणानामपि सन्देहो मम स्यान्नात्र संशयः। तवादर्शनजः शोको भूयो मां परितापयेत् दुःखादुःखपरामृष्टां दीपयन्निव वानर। अयं च वीरसन्देहस्तिष्ठतीव ममाग्रतः सुमहांस्त्वत्सहायेषु हरिवृक्षेषु हरीश्वर। कथन्नु खलु दुष्पारं तरिष्यन्ति महोदधिं तानि हरिवृक्षसैन्यानि तौ वानरवरात्मजौ। त्रयाणामेव भूतानां सागरस्येह लङ्घने शक्तिः स्याद्वैनते यस्य तव वा मारुतस्य वा। तदस्मिन् कार्यनिर्योगे वीरैवं दुरितक्रमे किं पश्यसे समाधानं त्वं हि कार्यविदां वरः। काममस्य त्वमेवैकः कार्यस्य परिसाधने पर्याप्तः परवीरघ्न यशस्यस्ते फलोदयः। बलैः समग्रैर्युधिमां रावणं जित्य संयुगे विजयी स्वपुरं यायात् तत्तस्य सदृशं भवेत्। बलैस्तु सङ्कुलां कृत्वा लङ्कां परबलार्दनः मां नयेद्यदि काकुत्स्थस्तस्य सदृशं भवेत्। यद्यथा तस्य विक्रान्तमनुरूपं महात्मनः भवेदाहवशूरस्य तथा त्वमुपपादय। तदर्थोपहितं वाक्यं प्रश्रितं हेतुसंहितं निशम्य हनुमान् शेषं वाक्यमुत्तरमब्रवीत्। देवि हरिवृक्षसैन्यानामीश्वरः प्लवतां वरः सुग्रीवः सत्यसम्पन्नस्तवार्थे कृतनिश्चयः। स वानरसहस्राणां कोटिभिरभिसंवृतः क्षिप्रमेष्यति वैदेही राक्षसानां निबर्हणः। तस्य विक्रमसम्पन्नाः सत्त्ववन्तो महाबलाः मनःसङ्कल्पसम्पाता निदेशे हरयस्थिताः। येषां नोपरिनाधस्तान्नतिर्यक्सज्जते गतिः न च कर्मसु सीदन्ति महत्स्वमिततेजसः। असकृत्तैर्महोत्साहैः ससागरधराधरा प्रदक्षिणीकृता भूमिर्वायुमार्गानुसारिभिः। मद्विशिष्टाश्च तुल्याश्च सन्ति तत्र वनौकसः मत्तः प्रत्यवरः कश्चिन्नास्ति सुग्रीवसन्निधौ। अहं तावदिह प्राप्तः किं पुनस्ते महाबलाः न हि प्रकृष्टाः प्रेष्यन्ते हीतरे जनाः। तदलं परितापेन देवि शोको व्यपैतु ते एकोत्पातेन ते लङ्कामेष्यन्ति हरियूथपाः। मम पृष्ठगतौ तौ च चन्द्रसूर्याविवोदितौ त्वत्सकाशं महासङ्घौ नृसिंहावागमिष्यतः। तौ हि वीरौ नरवरौ सहितौ रामलक्ष्मणौ आगम्य नगरीं लङ्कां सायकैर्विधमिष्यतः। सगणं रावणं हत्वा राघवो रघुनन्दनः त्वामादाय वरारोहे स्वपुरीं प्रति यास्यति। तदाश्वसि हि भद्रन्ते भवत्वं कालकाङ्क्षिणी
न चिराद् द्रक्ष्यसे रामं प्रज्वलन्तमिवानलम् निहते राक्षसेन्द्रे च सपुत्रामात्यबान्धवे त्वं समेष्यसि रामेण शशाङ्केनेव रोहिणी क्षिप्रं त्वं देवि शोकस्य पारं द्रक्ष्यसि मैथिली रावणं चैव रामेण द्रक्ष्यसे निहतं बलात् एवमाश्वास्य वैदेहीं हनूमान् मारुतात्मजः गमनाय मतिं कृत्वा वैदेहीं पुनरब्रवीत् तमरिघ्नं कृतात्मानं क्षिप्रं द्रक्ष्यसि राघवं लक्ष्मणं च धनुष्पाणिं लङ्काद्वारमुपागतम् न खदंश्रायुधान् वीरान् सिंहशार्दूलविक्रमान् वानरान् वानरेन्द्राभान् क्षिप्रं द्रक्ष्यसि सङ्गतान् शैलाम्बुदनिकाशानां लङ्कामलयसानुषु नर्दतां कपिमुख्यानामार्येयूथान्यनेकशः स तु मर्मणि घोरेण ताडितो मन्मथेषुणा न शर्म लभते रामसिंहार्दितैव द्विपः रुदमादेवि शोकेन मा भूते मनसो भयम् शचीव भर्त्रा शक्रेण सङ्गमेष्यसि शोभने रामाद्विशिष्टः कोऽन्योऽस्ति कश्चित् सौमित्रिणा समः अग्निमारुतकल्पौ तौ भ्रातरौ तव संश्रयौ नास्मिंश्चिरं वत्स्यसि देवि देशे रक्षो गणैरध्युषितेति रौद्रे न ते चिरादागमनं प्रियस्य क्षमस्व मत्सङ्गमकालमात्रम् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे 39 सर्गः जानकीकान्तस्मरणं जय जय राम राम।